Start. My name is Maptika. My mother name is Madhavi. My sister name is Pragnika. My father name is Kishore. Now I am gonna tell sixth chapter. Om Shri Paramatmane Namaha. Atha Sastodhyayah Atma Samyama Yogaha. Shri Bhagavan Vacha Anashita Kalma Kalam Karyam Karma Karoti Yaha Sasannyasi Cha Yogi Cha Naniragni Na Chakriya Yam Samyasi Prahu Yogam Tam Vidhi Pandava न हि सन्न्यस्तसङ्कल्पः योगी भवति कश्चन आरुरुक्षोन्मुनिर्योगं कर्मकारणमुच्यते योगारूढस्य तत्सेवा समकारणमुच्यते यदा हिनेन्द्रियातेषु न कर्मस्वनुसज्जते योगारूढस्तमोच्यते ऊढवेदात्मनात्मानं नात्मानमवसादयेत् आत्मैन्यहात्मनो बन्धुः आत्मैव అరే ఆ ఫోన్ లో కాల్ వస్తున్నట్టుంది నాకేం వినపడట్లేదు. స్టాప్ దట్ అలారం కాల్ ఏదో వస్తుంది. आत्मनस्तस्य हीनात्मैनात्मनाजितः अनात्मनस्य शत्रुत्वे वर्तेतात्मैव शत्रुवत् चिता मनः प्रशान्तास्य परमात्मा समाहितः शीतोष्ण सुखदुःखेषु तमानात्ममानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्तेत्युच्यते लोगी समलोष्टात्मकाञ्चनाः सुहृन्मित्रायुदासीना मध्यस्थद्वेषबन्धुषु साधुस्वजपापेषु समबुद्धिर्विशिष्यते योगी युञ्जते सततम् आत्मानं रहस्थितः एकाकीयचित्तमात्मा क्षीरपरिग्रहः स्वदेशे प्रतिष्ठाप्य शर्मासनमात्मना न च स्थितं न च नैचं चैलाजिनकुशोक्तं तत्रैकाग्रं मनः कृत्वा यद्चित्तेन्द्रियाक्रियाः उपविश्याशने युञ्जत् योगमात्मविशुद्धे समं कायशिरो गृहं दारेण स्थिरः सम्प्रेक्ष्य नाशिकाग्रं सन्दिशश्चन लोकेन प्रशान्तात्मावकितभिः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्चित्तः युक्तासीत् मत्परः युञ्जन्नेवं सदा मानं योगी विगत नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामनि गच्छति नाट्यस्तयोगोच्स्थिरचैकाग्रं मनस्तथा न चाति स्वप्नशीलस्य जागृतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्मृतनवबोधस्य योगो भवति दुःखः यदा विनीतं चित्तम् आत्मानं आत्मन्येव तिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्येतद्यथा इतो दीपो निवान्तस्थः नियङ्गते सोपमास्पृहा योगिनैश्चित्ते युञ्जतो योगमाप्तना यत्रो परमते चित्तं निरूढं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि दृश्यते सुखमात्यन्तिकं वित्त बुद्धिग्राह्यमतीन्द्रियं यत्र संशयान्सिश्लित ततः नं दचापं नामन्तेन यस्मिन् स्थितो निरुक्तेन गुणापीडश्चायते तं विद्या दुःखसंयोगं योगसेवया श्रेष्ठेन योक्तव्यः योगो निर्विघ्नः सकलप्रभुत्वं कामं त्यक्त्वा सर्वनाशेष्य मनस्संयेन्द्रिय ग्रामं विवेन्य समन्तः शनैः परमे बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तये यतो निश्चरति मनश्च ततस्ततो नियम्येत आत्मन्येव प्रशान्तमनसं हीनं योगिनं सुखम् उत्तमम् उपैति शान्तरजसं ब्रह्मभूतं कलिमशून्यं एवं सदात्मनः योगी विगतमानसः सुखेन ब्रह्मसंस्पर्शम् आत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शः एवं पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि च मे प्रणश्यति सर्वभूतस्थितं यो मां भजति तत्त्वमास्थितः सर्वदा वर्तमानोऽपि स योगी मे वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योजन सुखं वा यदि मा दुःखं स योगी परमो अर्जुनो वाच यो यां योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थिरं चञ्चलं हिम्मः कृत्वा परमातिबलभद्रूढं तस्याहं निग्रहं ये वायोरिव संस्कृतं श्रीभगवानुवाच संशयं महाबाहो मनोदुर्विग्रहं चलमभ्यसेन कौन्तेय वैराग्येन निवृत्ते असयदात्मना योगः दुष्प्रापयति मेव वश्यात् मनोजेत शक्यो वाप्तुम् उपयतः अर्जुनो वाच इति श्रद्धयोपितः योगचरितमानसः प्रयोग संसिद्धिं कामगतिं कृष्ण गच्छति कश्चिन्नवयविद्यः छिन्नप्रेम नश्यति अप्रतिष्ठो महाबाहो एतन्मे संशयं कृष्ण चैतन्य चतुर्मनस्य चेतसत्त्वदन्यसंशयस्याश्च चेतानिश्चुपपद्यते पादनेन उत्तरा विनाशस्य विद्यतेन कल्याणकृतिर्वृद्धिं तात गच्छति प्राप्य पुण्यकृतां लोकमिषित्वा शाश्वती समः सुचिनो श्रीमतां गेहे योगभ्रष्टो विजयति अथवा योगिनामेव कुले भवति धीमताम् एतद्दुर्लभतरं लोके जन्मे ईदृशं तत्तं बुद्धिसंयोगं लभते पूर्वदेहिकं चेततो भूयः संसिद्धो कुर्वन् पूर्वाभ्यासेन ह्रियते शोभिषः जिज्ञासुरपि योगस्य शब्दं ब्रह्माति वर्तते प्रज्ञानतमानस्तु योगी संशुद्ध कलुषः अनेकजन्म संसिद्धिं ततो याति परामरि तपस्ते
मतोदिका कर्म भ्रष्टाधिको योगी ज्ञानिभ्योऽपि मतोदिका योगी नाम सर्वेषां मद्गतीनान्तरात्मा श्रद्धावान् भजते एवं सम्यक् तथा ममतः ओम तस्सैति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयम योगो नाम षष्ठोऽध्यायः తపస్విభ్యోధికో యోగి చెప్పు. तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोदिकः कर्मभ्रष्टाधिको योगी ज्ञानिभ्योऽपि मतोदिकः कर्मभ्रष्टाधिको योगी ज्ञानिभ्योऽपि मतोदिकः कर्मभ्रष्टाधिको योगी ज्ञानिभ्योऽपि मतोदिकः తస్మా తస్మాద్ యోగి. तस्माद् योगी भव अर्जुन లాస్ట్ లైన్ తప్పు చెప్తున్నానా? చెప్పిందే చెప్తున్నావు. దేర్ ఆర్ సో మెనీ వర్డ్స్ విచ్ యు ఆర్ చేంజింగ్. ఓకే, తం విద్యా దుఃఖ సంయోగ. विद्या दुःख संयोगं योगं योग सेवया तं विद्या दुःख संयोगं योगं योग యోగ सेवया सनिष्ठेन योक्तव्यः योगो निर्विघ्न चेतसः నువ్వు చాలా లెటర్స్ తినేస్తున్నావు అసలు అర్థం కాకుండా. ఓకే, ఇక్కడ నుంచి తమ్ విద్యాత నుంచి 5-6 శ్లోకాస్ లో వర్డ్స్ అన్ని తినేసావు. అసలు ఏం అర్థం కావట్లా, చెప్పావా లేదా కూడా. ఓకే ఫైన్, జయ గురుదత్త, బీ దేర్.